ॐ नमो भगवते वासुदेवाय। अथ दशमोऽध्यायः। श्रीशुक उवाच। अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः। मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणम्। वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा। भूतमात्रेन्द्रियधियां जन्मसर्ग उदाहृतः। ब्रह्मणो गुणवैषम्याद् विसर्गः पौरुषः स्मृतः। स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः। मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः। अवतारानुचरितं हरेश्चास्यानुवर्तिनां। शतामीश कथाः प्रोक्ता नानाख्यानोपबृंहिताः। निरोधोऽस्यानुशयन्मात्मनः सह शक्तिभिः। मुक्तिर्हेत्वान् यथारूपं स्वरूपेण व्यवस्थितिः। आभासश्च निरोधश्च यतश्चाध्यवशीयते। स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते। योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः। यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः। एकमेकतराभावे यदा नोपलभामहे। त्रितयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः। पुरुषोऽण्डं विनिर्भिद्य यदासौ स विनिर्गतः। आत्मनो यन्मनवेच्छन्नपोस्राक्षेच्छुचिः शुचिः। ताश्ववातशीतश्वसृष्टासु सहस्रपरिवत्सरान्। तेन नारायणो नाम यदापः पुरुषोद्भवाः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च। यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया। एको नानात्वमन्वेच्छन् योगतल्पात् समुत्थितः। वीर्यं हिरण्मयं देवो मायया व्यसृजत्त्रिधा। अधिदैवमथाध्यात्ममधिभूतमिति प्रभुः। यथैकं पौरुषं वीर्यं त्रिधा भिद्यते तच्छृणु। अन्तः शरीर आकाशात् पुरुषस्य विचेष्टतः। ओजः सहो बलं यज्ञे ततः प्राणो महानशुः। अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु। अपानन्तमपानन्ति नरदेवमिवानुगाः। प्राणेन क्षिपताक्षोत्त्रिडन्तरा जायते प्रभोः। पिपासतो जक्षतश्च प्राङ्मुखं निर्भिद्यत। मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते। ततो नानारसो यज्ञे जिह्वया योऽधिगम्यते। विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः। जले वै तस्य शुचिरं निरोधः समजायत। नासिके निर्भिद्येतां दोधूयति नभस्वति। तत्र वायुर्गन्धवहो घ्राणो नशि जिघ्रीक्षतः। यदात्मनि निरालोकमात्मानं च दिदृक्षतः। निर्भिन्ने ह्यक्षिणे तस्य ज्योतिश्चक्षुर्गुणग्रहः। बोध्यमानस्य ऋषिभिरात्मनस्तज्जिघ्रीक्षतः। कर्णौ च निर्भिद्येतां दिशः क्षोत्रं गुणग्रहः। वस्तुनो मृदुकाठिन्यलघुगुर्वोष्णशीततां। जिघ्रीक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः। तत्र चान्तर्बहिर्वातस्त्वचा लब्धगुणो वृतः। हस्तौ रुरुहतुस्तस्य नानाकर्मचिकीर्षया। तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयम्। गतिं जिगीषतः पादौ रुरुहातेऽभिकामिकाम्।
पद्भ्यां यज्ञः स्वयं हव्यं कर्मभिः क्रियते नृभिः निर्भिद्यदशिष्णो वै प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत श्रीश्रेक्षोर्धातुमलं निर्भिद्यत वै गुदम् ततः पायुस्ततो मित्र उत सर्ग उभयाश्रयः आशिश्रिप्सोः पुरः पुर्यानाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वमुभयाश्रयम् आदितशोरन्नपानानामाशन् कुक्षान्त्रनाडयः नद्यः समुद्राश्च तयोस्तुष्टिः पुष्टिस्तदाश्रयै निदिध्याशोरात्ममायां हृदयं निर्भिद्यतौ ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च त्वक् चर्ममांसरुधिर्मेदो मज्जास्ति धातवः भूम्यप्तेजो मयाः सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिः सावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति मायासृष्टिविपश्चितः सवाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते सकर्मा कर्मकः परः प्रजापतीन्मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याध्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचाश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातु धानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् गिरीन्द्रिपसरीसृपान् द्विविधाश्चतुर्विधा येऽन्ये जलस्थलनभौकशः कुशलाकुशलामिश्राः कर्मणां गतयस्त्विमाः सत्त्वं रजस्तम इति तिस्रः सुरेन्द्रिनारकाः तत्राप्यैकैकशो राजन् भिद्यन्ते गतयस्त्रिधा यदैकैकतरोऽन्याभ्यां स्वभाव उपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाते स्थापयन् विश्वं तिर्यं नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत् सृष्टमिदमात्मनः संनियच्छति कालेन घनानेकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेत्थं भावेन हि परं द्रष्टुमर्हन्ति शूरयः नास्य कर्मणि जन्मादौ परस्यानो विधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि ततो अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहम् यथा पुरस्ताद्व्याख्यास्ये पाद्मं शृणु शौनक उवाच यदाहनो भवान् सूतो क्षत्ता भागवतोत्तमः चचार तीर्थानि भुवस्त्यक्त्वा बन्धून् सुतुस्त्यजान् पुत्रकोशार्वेस्तस्य संवादोऽध्यात्मसंश्रितः यद्वास भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहि नस्तदिदं सौम्य विदुरस्य विचेष्टितम्
बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः। सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन महामुनिः। तद्वौभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः। ॐ जय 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 श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे दशमः श्रीकृष्णार्पणमस्तु। द्वितीयः स्कन्धः। हरिः ओं तत्सत्।